श्रीहरि श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनामस्तोत्रम्। ओम विश्वं विष्णुरष्टकारो भूतभव्यभूतप्रभुः भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी कृतज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोपहो श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः बहुरीश्वरः स्वयंभूः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थाविष्टः स्थावरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतात्रिककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कुतरात्मवान् सुरेशः शरणं शर्म विश्वरताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपरमे आत्मा सर्वयोगविनिःश्रुतः वसुरसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुविश्योनिः शुचिश्रावः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्वांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्युश्चतुर्दष्ट्रचतुर्भुजः भ्राजुष्णुर्भोजनं भोक्ता चैष्णुर्जगदादिजः अनघो विजयो जेता विषयोनिः पुनरसुः उपेन्द्रो वामनः प्रांशो मोघः चुचुरुजितः अतीन्द्रः संग्रह सर्गो धुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपहो श्रीमान् मे आत्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः तपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मक्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरोत्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः तृग्वी वाचस्पतिरुदार्धीः अग्रणीर्ग्रामणीः श्रीमन्यायो नेता समीरणः सहस्रमूर्ध्रा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वही नलिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृगुशो भुगुभुः सत्कर्ता सत्रुतः साधुर्जहुर्नारायणनरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टपृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुवृषपर्वा ऋषोदरः वर्धनो वर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो सुदोसुः नैकरूपो बृहद्रूपः चिपविष्टः प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः ऊर्ध्वः स्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्कराद्युतिः अमृतांशोद्भवो भानुः शाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नेकमायो महाशनः
अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तचेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषोरुषः क्रोधः क्रोधकुत्कार्ता विश्वभावुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्योर्दो वायुवाहनः वासुदेवो वरोद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः चितावर्तः पद्मी पद्मिनभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरबृहत् महार्धयुद्धोरुद्धात्मा महक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तमित्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान्मिताचनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः परधीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नयोन्नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः प्रदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः दर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामौष्यदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मयुपो महानकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षमः समीहनः यज्ञैज्यो महेज्यश्च कतुः सतरं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुरुदारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मी सदसत्क्षरं क्षरम् अविज्ञाता सत्रांशविधाता कुतलक्षणः गभस्तिनेमिः तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत्पृद्भोक्ता कपीन्द्रो भूर्दक्षिणः सोमपोऽमृतपः सोमः प्रजत्प्रसत्तमः विनयो जयः सत्यसन्धो दशारिः तत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधरन्तात्मा महोदधिजोऽन्तकः अजो महर्षिः स्वाभायोजितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तक्रोत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णोरुडः सङ्कषणोच्युतः वर्णो वर्णो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलाविदः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरशुर्दारणो द्रविणप्रदः दिविस्फुत्सरो दृग्व्यासो वाचस्पत्रयोनिजः त्रिसामा सामगः सामा निर्वाणं भेषजं भीषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शातिदः स्त्रष्टा कुमुदः कोवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षीमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः चितानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतचक्षुर्णीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः
अर्चिष्मा निश्चितः कुंभो शुद्धात्मा शोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशो प्रविष्णोर्वीरोऽनन्तो धनुञ्जयः ब्रह्मण्यो ब्रह्मकुद्ब्रह्मा ब्रह्म ब्रह्मवर्धनः ब्रह्मोद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोर्गः महाकृतुर्महायज्वा महायज्ञो महाविः स्तव्यः स्तवप्रियः स्तोत्रं तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तननामयः मनोजवतीर्थकरो सुरेता वसुप्रदः वसुप्रदो वासुदेवो सुषमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किम् एतत्पदमुन्नुतमम् लोकबन्धुर्लोकनाथो माधवो भक्तोत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशिरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृग् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोर्षोधिसिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुः चतुर्युवश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जो दुर्तिर्गमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्म महकर्म कृतकर्म कृतागमः उद्भवः सुंदरः सुन्दोरत्नाभः सुरोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पवनो निलः अमृताशो अमृतोपहुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजुच्छत्रुतापनः न्याग्रोधोदुम्बरो शत्थश्चणुरान्ध्र निषूदनः सहस्रार्चिः सप्ताजुवः सप्तैदः सप्तवाहनः अमूर्तिरणघो चिन्त्यो भयकृद्भयनाशनः अणुभृत्कृशः स्थूलो गुणभृर्गुणो महान् अधृतः सुधृतः स्वास्यः प्रग्वांशोंशोर्धनः भारवृत्खातीतो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वास्नात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हिः प्रियाकृत्प्रीतिवर्धनः विहास गतिर्ज्योतिः सुरुचिरुद्भुगुभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत्भुग्भोक्ता सुखदो नैकजो गृजः अनिर्विण्णः सदामश्रीलोकाधिष्ठानमद्भुतः सनातनाततमः कपिलः कपिरप्रियः स्वस्तिदः स्वस्तिकृस्वस्ति स्वस्तिभुक्स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशुलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्योधुस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमुनिर्भयापहः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरोरुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तत्थाचारः प्रणदः प्रणवः पणः प्रमाणं प्रणनिलयः प्रणभूत्प्रणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिरज्वा यज्ञांगो यज्ञवाहनः
यज्ञ वृद्ध्यग्न कृध्यग्नि यज्ञ भुग्यग्न साधनः यज्ञांत कृध्यग्नि घुयमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदनः स्रष्टा द्वितीयः पापनाशनः शंखाभृन्नन्दकी चक्री शांगधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहणायुधः।